అందరూ కూడా మమ అనుకోండమ్మా. మమ యజమానస్య ఉపాత్త సమస్త దుర్దక్షయ ద్వారా శ్రీ పరమేశ్వర ఉద్దేశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం చ శుభే శోభన ముహూర్తే శ్రీ మహావిష్ణురాజ్ఞయా ప్రబద్ధమానస్య ఆద్య బ్రాహ్మణ द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्य प्रदेशे श्रीकृष्णा गोदावर्योर्मध्यदेशे श्रीविद्याशक्तिपीठसन्निधौ अस्मिन् वर्धमानं व्यावहारिक चान्द्रमानेन प्रभवादेशस्तु संवत्सराणां मध्ये श्री पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे तृतीयायां तिथौ वासरः वासरस्तु अद्य मंदवासर प्रयुक्तायां अश्विनी नक्षत्र प्रयुक्तायां शुभकरण शुभयोग शुभकरणादि एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्रीमान श्रीमतः गोत्रोद्भवस्य श्रीमान श्रीमतः गोत्रोद्भवस्य भार्गवस्य गोत्रोद्भवस्य रवीन्द्ररामनामधेयस्य तस्य धर्मकान्तायाः शैलजानामधेयवत्याः श्रीनित्नामधेयस्य श्रीजानामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं हरितसगोत्रोद्भवस्य वेंकटरमण शर्मा नामधेयस्य तस्य धर्मकान्तायाः अरुणानामधेयवत्याः सह कुटुम्बानां क्षेमदासिद्ध्यर्थं वसिष्ठसगोत्रोद्भवस्य चंद्रशेखर शर्मा नामधेयस्य राजेश्वरम्म नामधेयवत्याः हरीश नामधेयस्य नागमल्लिका नामधेयवत्याः सह कुटुम्बानां हरितसगोत्रोद्भवस्य ऋतीश भरद्वाज नामधेयस्य नागहारिका नामधेयवत्याः सह कुटुम्बानां क्षेमदासिद्ध्यर्थं येर्वंक गोत्रोद्भवस्य तिरुपति रेड्डी नामधेयस्य मंजुला नामधेयवत्याः श्रीनिधि रेड्डी नामधेयस्य श्रीशांत रेड्डी नामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं कामिल्ल गोत्रोद्भवस्य राघवेंद्र रेड्डी नामधेयस्य मंजु भार्गवी नामधेयवत्याः अंजना रेड्डी नामधेयस्य संजना रेड्डी नामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं एदनोल्ल गोत्रोद्भवस्य चन्नारेड्डी नामधेयस्य अमृतम्म नामधेयवत्याः भुवनेश्वर रेड्डी नामधेयस्य रवळिका नामधेयवत्याः मान्वित नामधेयस्य निहांश नामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं कौंडिन्य गोत्रोद्भवस्य यशवंत नामधेयस्य सिंधुजा नामधेयवत्याः श्रियांश नामधेयस्य कार्तिकेय नामधेयस्य सिंधुष कार्तिकेय श्रियांश कार्तिकेय नामधेयस्य सह कुटुम्बानां सविता नामधेयवत्याः सह कुटुम्बानां क्षेमदासिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य वेंकट सूर्यनारायण मूर्ति नामधेयस्य तस्य धर्मकान्तायाः राधिका नामधेयवत्याः भावना श्रीकृति नामधेयवत्याः पावना श्रीकृति नामधेयवत्याः सह कुटुम्बानां क्षेमदासिद्ध्यर्थं नाभिल गोत्रोद्भवस्य शेखरं नामधेयस्य चंद्रकला नामधेयवत्याः श्रीनिवास नामधेयस्य स्वप्ना नामधेयवत्याः साई सिद्धार्थ नामधेयस्य साई सुहान नामधेयस्य साई सुहान नामधेयस्य सह कुटुम्बानां अंडुगुल गोत्रोद्भवस्य शैलजा नामधेयवत्याः प्रमीला नामधेयवत्याः श्रीनिवास नामधेयस्य श्रीस्मिता नामधेयवत्याः सुनहिरी नामधेयस्य सावित्री नामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं अम्मा मी गोत्र ओम कौंडिन्यसगोत्रोद्भवस्य नारायण चक्रवर्ती शर्मा नामधेयस्य तस्य धर्मकान्तायाः ललिता नामधेयवत्याः साई किरण नामधेयस्य विजय दुर्गा नामधेयस्य नागश्री विद्या नामधेयस्य साई चरण नामधेयस्य साई वेंकट सारिका नामधेयस्य सह कुटुम्बानां क्षेमदासिद्ध्यर्थं अम्मा गोत्र చెప్పండి उदनोल्ल गोत्रोद्भवस्य इंद्रारेड्डी नामधेयस्य प्रशांति नामधेयवत्याः
साई नरसिंहारेड्डी नामधेयस्य कमलकांत रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारतसगोत्रोद्भवस्य रवीन्द्रराव नामधेयस्य शैलजा नामधेयस्य श्रीनिधि नामधेयस्य श्रीजा नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं हरितसगोत्रोद्भवस्य श्याम बाबू नामधेयस्य विशाला नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं हरितसगोत्रोद्भवस्य राम बाबू नामधेयस्य पद्मावती नामधेयत्याः नितीश भरद्वाज नामधेयस्य निहारिका नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं आराध्या नामधेयत्याः अभिनीत नामधेयस्य विघ्नेश नामधेयस्य निखिल नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पशुपतिगोत्रोद्भवस्य राजरेड्डी नामधेयस्य सरिता नामधेयत्याः दिव्या नामधेयस्य धीरज नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं गुडिबाल गोत्रोद्भवस्य रामलिंगारेड्डी नामधेयस्य शारदा रेड्डी नामधेयस्य ऋतिका रेड्डी नामधेयस्य दीक्षिता रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं एर्वाक गोत्रोद्भवस्य तिरुपति रेड्डी नामधेयस्य मंजुला नामधेयस्य श्रीनिधि रेड्डी नामधेयस्य श्रीशांत रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पुदरोळ गोत्रोद्भवस्य इंद्रारेड्डी नामधेयस्य प्रशांति नामधेयत्याः नरसिंहारेड्डी नामधेयस्य कमलकांत रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं कामळ गोत्रोद्भवस्य राघवेंद्र रेड्डी नामधेयस्य मंजु भार्गवी नामधेयस्य अंजना रेड्डी नामधेयस्य संजय रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं कौशिक गोत्रोद्भवस्य निरंजन देसाई नामधेयस्य सुमन देसाई नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं विश्वामित्र गोत्रोद्भवस्य बच्चा सुधाकर शर्मा नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पैडिपाल गोत्रोद्भवस्य वेणुगोपाल रेड्डी नामधेयस्य रमादेवी नामधेयत्याः मनीष रेड्डी नामधेयस्य मेधश्री नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं एंपल्ल गोत्रोद्भवस्य लक्ष्मीदेवी नामधेयस्य वीरशेखर रेड्डी नामधेयस्य कत्तिश्रामणी रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य प्रवीण कुमार नामधेयस्य शिरेशा नामधेयस्य दुर्गा प्रणव देशपांडे नामधेयस्य अनिल देशपांडे नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य चंद्र नामधेयस्य मल्लिका नामधेयत्याः साई विश्वनाथ नाम दावलिया नामधेयत्याः निभीरा नामधेयस्य साई चरणी नामधेयस्य मोहन नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं काश्यप गोत्रोद्भवस्य लक्ष्मी प्रसाद नामधेयस्य उमा नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पर्णान भक्तों गोत्रोद्भवस्य भारती नामधेयस्य सोमशेखर नामधेयस्य निखिल नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं जटपाल गोत्रोद्भवस्य नरसिंहारेड्डी नामधेयस्य सरोजम्म नामधेयत्याः कौंडिन्य गोत्रोद्भवस्य यशवंत नामधेयस्य सिंधुजा नामधेयस्य श्रीयांश नामधेयस्य कार्तिकेय नामधेयस्य यजमानस्य जनकस्य सबिता नामधेयत्याः सनग ब्रह्मर्षि गोत्रोद्भवस्य श्रीनिवास नामधेयस्य राधा प्रिय नामधेयस्य साई सहर्ष नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भानुमन् ब्रह्मर्षि गोत्रोद्भवस्य अंजल्य नामधेयस्य अरुणा नामधेयस्य दासोजी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भानुमन् महर्षि गोत्रोद्भवस्य रमेश नामधेयस्य ज्योति नामधेयः वेंकटेश नामधेयस्य झांसी नामधेयत्याः अद्वैता नामधेयस्य साई कृष्ण नामधेयस्य गायत्री नामधेयत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं मुक्कनोळ गोत्रोद्भवस्य लक्ष्मी नरसिंहारेड्डी नामधेयस्य पल्लवी नामधेयत्याः साई अमोघ रेड्डी नामधेयस्य बद्री विशाल रेड्डी नामधेयस्य यजमानस्य जनकस्य रामरेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य राधा कृष्ण नामधेयस्य जयश्री नामधेयत्याः अच्युता नामधेयस्य लक्ष्मी साई कार्तिक नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य रेणुकाबाई नामधेयस्य आनंद सिंह नामधेयस्य निहारिका नामधेयत्याः परिणिता वैभव नामधेयस्य सुरेंद्र नामधेयस्य अनोज सिंह नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं सुभेक्षर गोत्रोद्भवस्य रामचंद्र नामधेयस्य गीता नामधेयस्य प्रवीण नामधेयस्य सुनीता नामधेयस्य कार्तिकेय नामधेयस्य कल्याण राम नामधेयस्य हरिदास गोत्रोद्भवस्य नागेश्वर राव नामधेयस्य ललिता नामधेयत्याः वशिष्ठ गोत्रोद्भवस्य विश्वनाथराज नामधेयस्य हेमलता नामधेयत्याः सूरज भानु नामधेयस्य स्नेहा नामधेयत्याः यदुनोळ गोत्रोद्भवस्य भुवनेश्वर रेड्डी नामधेयस्य रमणिका नामधेयत्याः मन्वित रेड्डी नामधेयस्य श्री हर्ष रेड्डी नामधेयस्य सहल कुटुम्बानां क्षेमदा सिद्ध्यर्थं नाभिल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य स्वप्ना नामधेयत्याः साई सिद्धार्थ नामधेयस्य साई सुहान नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं
परिषद ब्रह्मर्षि गोत्रोद्भवस्य लक्ष्मणराव नामधेयस्य हेमा नामधेयस्य कार्तिकेय नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पाण्डव गोत्रोद्भवस्य संतोष कुमार नामधेयस्य शरण्या नामधेयवत्याः हरितस गोत्रोद्भवस्य कुर्रपोलु श्रीनिवास शर्मा नामधेयस्य तस्य धर्मकान्तायाः सुजाता नामधेयवत्याः अनयोर्दम्पत्योः गर्भसुपुत्रस्य सुब्रह्मण्य साई रोहित शर्मा नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पप्पगोत्रोद्भवस्य शिवतेजा गुरु नामधेयस्य लक्ष्मीप्रसन्ना नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं पुलिशत्न गोत्रोद्भवस्य अशोक कुमार नामधेयस्य पद्मा नामधेयवत्याः तेजस्विनी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य वेंकट भास्कर शर्मा नामधेयस्य नित्य कल्याणी नामधेयस्य रोहिता नामधेयस्य श्रीकांति नामधेयस्य साई कल्याण राम नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य साई राम गीतानंद नामधेयस्य भारद्वाज गोत्रोद्भवस्य अनुराधा नामधेयवत्याः प्रसाद नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं हरित गोत्रोद्भवस्य वेंकटरमण नामधेयस्य अरुणा नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं हरित गोत्रोद्भवस्य चंद्रशेखर नामधेयस्य श्राव्य नामधेयस्य श्रीवत्स गोत्रोद्भवस्य सचिन धीरज नामधेयस्य जननी नामधेयवत्याः श्रीशक्ल गोत्रोद्भवस्य रमेश नामधेयस्य श्रीवाणी नामधेयस्य अपर्णा नामधेयस्य भव्या नामधेयस्य विशालाक्षी नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं यनिशक्ल गोत्रोद्भवस्य श्रीधर गुप्ता नामधेयस्य राज्यलक्ष्मी नामधेयवत्याः पवन साई नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं चागोळ गोत्रोद्भवस्य चंद्रमौली नामधेयस्य संतोषी नामधेयवत्याः मौनिका नामधेयस्य शिवचंदन नामधेयस्य अंजनम नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य वेंकट सूर्यनारायण मूर्ति नामधेयस्य राधिका नामधेयवत्याः पावन श्री कृते नामधेयस्य वशिष्ठ गोत्रोद्भवस्य चंद्रशेखर शर्मा नामधेयस्य राजेश्वरी नामधेयस्य रघुट्ल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य माधवी नामधेयस्य वेंकट साई नामधेयस्य लक्ष्मी नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं कामकायन शिष्योन गोत्रोद्भवस्य सत्यनारायण नामधेयस्य पद्मावती नामधेयवत्याः वेंकट रमणमूर्ति नामधेयस्य नामधेयवत्याः राघवेंद्र लक्ष्मी नामधेयस्य सत्यश्रुति नामधेयस्य रविशंकर नामधेयस्य सत्यपावनी नामधेयस्य कृष्णमोहन नामधेयस्य पद्मप्रिया नामधेयवत्याः सहकुटुम्बानां क्षेमदा गोत्रोद्भवस्य मधुसूदन राव नामधेयस्य गायत्री नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं माधव गोत्रोद्भवस्य गोविंद कुमार नामधेयस्य सुधा नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं सुब्रह्मण्य शास्त्री नामधेयस्य वेंकटरामकृष्ण शर्मा नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं सदृश गोत्रोद्भवस्य वेंकटेश नामधेयस्य चंद्रकला नामधेयस्य राजेश नामधेयस्य सुरेश नामधेयस्य राकेश नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं अंडुकुल गोत्रोद्भवस्य शैलजा नामधेयवत्याः लीला नामधेयवत्याः श्रीनिवास नामधेयस्य श्री स्मिता नामधेयवत्याः सुनः नामधेयवत्याः सावित्री नामधेयस्य मूलकल गोत्रोद्भवस्य मल्लिकार्जुन नामधेयस्य राज्यकला नामधेयवत्याः उमा महेश्वरी नामधेयवत्याः दीपिका नामधेयस्य लोक्य उमा नामधेयवत्याः गिरीश नामधेयस्य सरिता नामधेयस्य प्रतीक नामधेयस्य पार्थो नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं भारद्वाज गोत्रोद्भवस्य प्रवीण कुमार नामधेयस्य शिरीषा नामधेयवत्याः दुर्गा प्रणव नामधेयस्य अनय नामधेयवत्याः देशपांडे नामधेयस्य सहकुटुम्बानां सिद्ध्यर्थं वसिष्ठ गोत्रोद्भवस्य चंद्रशेखर शर्मा नामधेयस्य राजेश्वरी नामधेयवत्याः हरीश नामधेयस्य नागमल्लिका नामधेयवत्याः श्रीधर कात्यायनी नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं हरित गोत्रोद्भवस्य नितीश भरद्वाज नामधेयस्य नागहारिका नामधेयवत्याः विजय कुमार नामधेयस्य अनंत लक्ष्मी नामधेयवत्याः चिरकुरोळ गोत्रोद्भवस्य प्रशांत रेड्डी नामधेयस्य साहिती रेड्डी नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं ఇంకే ఎవరైనా గోత్రనామాలు రావాల్సిన వాళ్ళు ఎవరైనా ఉంటే చెప్పండి అమ్మా. కమండల గోత్రోద్భవस्य शिवप्रसाद नामधेयस्य नागरत्ना नामधेयवत्याः प्रहल्लाद नामधेयस्य सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं इल्लंदल गोत्रोद्भवस्य कमलाकर नामधेयस्य तुलसीदेवी नामधेयवत्याः सृजन लक्ष्मी नामधेयस्य ऋतिका नामधेयवत्याः सहकुटुम्बानां क्षेमदा सिद्ध्यर्थं